કોણ ભરો સાહે મમ તું જગત ને કોણ સાહે મમ તું જગત में. सत्यनारायण भगवानके पूजा भऽ रहल अइ तऽ सबगोटा देखू कतेक बढ़िआँसँ पूजा भऽ रहल अछि। एहि तेल दियौ। आइ हमर पोताके बर्थडे, फर्स्ट बर्थडे, तकर भऽ रहल अइ पूजा, देखू। नानी, बंद नहीं कर के एकरा। 9 मिनट भेलै। देखैत छी पूजा पाठ कखनो कमरो सबके। ब्राह्मण बाबू यौ कनियो कनियो होइयौ ने सहाय। ब्राह्मण बाबू यौ कनियो कनियो होइयौ ने सहाय। पहिने मगै छी ब्राह्मण, पहिने मगै छी ब्राह्मण, सिर के सिन्दुरवा। ब्राह्मण बाबू यौ जुगे जुगे रहै अही बात। ब्राह्मण बाबू यौ कनियो कनियो होइयौ ने सहाय। तखन मङ्गै छियौ ब्राह्मण, तखन मङ्गै छियौ। First number. ब्राह्मण भतीजवा। ब्राह्मण बाबू यौ उजरल नैहर दिया ने बसाय। ब्राह्मण बाबू यौ कनियो कनियो होइयौ ने सहाय। तखन मङ्गै छियौ ब्राह्मण, तखन मङ्गै छियौ ब्राह्मण, गोदी के बलकवा। ब्राह्मण बाबू यौ, ब्राह्मण बाबू यौ गोपिया पर होइयौ ने सहाय। ब्राह्मण बाबू यौ बाझिन पद दिया ने छोड़ाई। ब्राह्मण जल्दी बैठ। बैठ ना। कनिये कनियो होइयौ ने सहाय। तखन मङ्गै छियौ ब्राह्मण, तखन मङ्गै छियौ ब्राह्मण, दान सुनमा। ब्राह्मण बाबू यौ। पार होइयौ ने सहाय। अहाँ कतऽ रखले छी? नहि याद है हम। देखियौ, कतेक बढ़िआँ से तहन पूजा भऽ रहल छै। सब गोटा देखू लाइव। Thank you Abhishek ji, thank you. बौआ। हम नहि देखलहुँ हँ, अहाँ नानी रखलियै कतऽ? एहि सब देखियौ ने, हेतै कतऽ? अहाँ रखलियै कतऽ से याद है? भैया, कतऽ है? पैकेट पैकेट दऽ दियै, कनि दऽ दियै। अथी, कनि। अखन कोन गाना लेबै? कटबे नहि कखनो। पढ़ाइमे मोन नहि लगै छै, पढ़िए नहि सकै। फर्स्ट नहि करै छी। हैं? फर्स्ट नहि करै छी। और फर्स्टो नहि करै छी। आ विराट, हाथ जोड़ि लिअ। ओम माधवाय नमः। ओम माधवाय नमः। ओम केशवाय नमः। ओम केशवाय नमः। फिर से दियो। ओम गोविंदाय नमः। ओम गोविंदाय नमः। हनुमान किए केलहुँ लंका पुरी जाई के। अपवित्र प्रभु ने बुझाई के ना। हनुमान किए केलहुँ लंका पुरी जाई के, कहू ने बुझा के। नानी, अपना लिस्ट खोलियो। पहिले से तू बान हम बनलहुँ, तखन ओहि पार हम गेलहुँ। पहिने से तू बान हम बनलहुँ, तखन ओहि पार हम गेलहुँ। तखन सीता पता लगेलहुँ लंका जाई के, कहू नहि बुझाई के ना। तखन सीता पता लगेलहुँ लंका जाई के, कहू न बुझाई के ना। तखन अशोक वाटिका गेलहुँ, ओहिमे फल फूल हम खेलहुँ। तखन अशोक वाटिका गेलहुँ, ओहिमे फल फूल हम खेलहुँ। तखन अक्षय कुमार के मारलहुँ लंका जाई के, कहू ने बुझाई के ना। हनुमान किए केलहुँ लंका पुरी में जाई के, कहू ने बुझाई नानी, के। हाथ दर्द भऽ रहल है। ना। तखन नंगड़ी हम बढ़ेलहुँ, ओहिमे रुइ तेल लेपटलहुँ। पहिने नंगड़ी हम बढ़ेलहुँ, ओहिमे रुइ तेल लपटलहुँ। तखन लंका पुरी डाहलहुँ। सुडाही के कौने बुझाई के ना। हनुमान किए केलहुँ लंका पुरी में जाई के कौने बुझाई के। पंचदेवताभ्यो नमः एतानि पुष्पाणि ओम श्री सूर्यादि पंचदेवताभ्यो नमः एतानि पुष्पाणि ओम श्री सूर्यादि पंचदेवताभ्यो नमः। इदं बिल्वपत्रम् ओम श्री सूर्यादि पंचदेवताभ्यो नमः। इदं दुर्वासम् ओम श्री सूर्यादि पंचदेवताभ्यो नमः। इदं दुर्वासम् श्री सूर्यादि पंचदेवताभ्यो नमः। एक धूप पान के अति कागज में छिड़का दिए तो। पूजा पान के निकाल बेटा। वही प्लेट में दे देना। ठीक है, इसको ले। कोन? अच्छा, बकर। हमर हँ, तऽ आब अबै छै। एक कप पान। कनी कर। कनी एकरा घुसा। एकरा घुसा नहि दे कनी। देखियौ सबगोटा सत्यनारायण के पूजा देखियौ। भगवान के प्रणाम कीजिए सभी लोग और सत्यनारायण भगवान को, और सत्यनारायण का कथा चल रहा है। और उसके बाद लाइक एंड शेयर कर दीजिएगा। एतानि गन्धपुष्पं सूर्यादेवताभ्यो नमः। लाओ लाओ लाओ, हाँ दो करिए। हेलो। भूर्भुवस्सुः भगवान श्री विष्णु। पूजा होइ छै, देखबै? नहि, शुरू भेलैए, देखा करै छी वीडियो कॉल तऽ। और सब बढ़िया? सब बढ़िया है ना? किछु कहि। एते जपतिला ओम भगवते श्री विष्णवे नमः। एते जपतिला ओम भगवते श्री विष्णवे नमः। एते जपतिला ओम भगवते श्री विष्णवे नमः। ठीक छै, करै छी कनि वीडियो कॉल लगा कऽ नानीके देखा दे। श्री विष्णु नवे नमः। एतानि पुष्पाणि ओम भगवते श्री विष्णु नवे नमः। एतानि पुष्पाणि ओम भगवते श्री विष्णु नवे नमः। तुलसी। इदं तुलसीपत्रं ओम भगवते श्री विष्णवे नमः। इदं तुलसीपत्रम् ओम भगवते श्री विष्णवे नमः। इदं तुलसीपत्रं ओम भगवते श्री विष्णवे नमः। इदं बिल्वपत्रं ओम भगवते श्री विष्णवे नमः। इदं दुर्वादलं भगवते श्री विष्णवे नमः। इदं दुर्वादलं ओम भगवते लगा देली माथे। भगवते श्री विष्णवे नमः। एतानि केशवं कृष्ण दामोदरम् अच्युतं केशवं कृष्ण दामोदरं राम जानकी वल्लभम। कौन कहते हैं भगवान आते नहीं? कौन कहते हैं भगवान आते नहीं? तू मीरा के जैसे बुलाते नहीं, कोई मीरा के जैसे बुलाते नहीं। अच्युतं केशवं कृष्ण दामोदरं राम नारायणं जानकी वल्लभं राम नारायणं जानकी वल्लभं। कौन कहते हैं भगवान खाते नहीं, कौन कहते हैं भगवान खाते नहीं, बर सबरी के जैसे खिलाते नहीं, बेर सबरी के जैसे खिलाते नहीं। अच्युतम केशवम कृष्ण दामोदरम नारायणम वल्लभं राम नारायणम जानकी वल्लभम। कौन कहते हैं भगवान सोते नहीं, कौन कहते हैं भगवान सोते नहीं, माँ यशोदा के जैसे सुलाते नहीं, माँ यशोदा के जैसे सुलाते नहीं। अच्युतम केशवम कृष्ण दामोदरम अच्युतम केशवम कृष्ण दामोदरम राम नारायणम जानकी वल्लभम राम नारायणम जानकी वल्लभम। कौन कहते हैं भगवान नाचते नहीं, कौन कहते हैं भगवान नाचते नहीं, गोपियों की तरह तुम नचाते नहीं, गोपियों की तरह कोई नचाते नहीं। अच्युतम केशवम कृष्ण दामोदरम रामायणम जानकी वल्लभम राम नारायणम जानकी वल्लभम। सब कऽ लेतै नहि, दुनू चलि गेलै मोबाइल लऽ कऽ। कॉल पर छै, वीडियो नहि बनै छै। नानी वीडियो कॉल पर। स्थापन पूर्वकम तदङ्कत्वेन सानू बैसै छै। गणपत्यादि पूजनं आँ? पूजन पूर्वक पूर्वाङ्गीकृत सूर्यादि पंचदेवता पूजन पूर्वक भगवान श्री सत्यनारायण पूजनं व्रत कथा श्रवण श्रवणं चाहं चाहं करिष्ये। अहाँके अबैया नानी? बढ़िआँ से देखाइ दैया? सिन्दूर के ठोक लगा दियौ। संकट भऽ गेलै। टिका टिका लेते बुआ। नानी देखाइ दैया ने? भगवान विष्णु मंगलम कतेक सुन्दर बैसल छै से। बनि सकलै। बाबा के नहि? इम्हरे छै, घंटी उम्हरे छै, की घंटी छै? पूजन के बाद एक नंबर के अपन कर लिया, ई कर लिया, हमर कर छोड़ दिया, ये लेबै। सोमने लागल छै तो। अहाँ घंटी से बेसी आवाज खूब छै तऽ। लऽ लिअ, वएह बनै छै। दे दे। नानी कहलकै दे। जा के ले इच्छा लिया। आप किनको पूजा अच्छा तऽ कलश कलश की पूजा जय जय। हैं? राम लक्ष्मी। हाँ। जय। आप उसी से क्रमशः भगवान विष्णु के भगवान लक्ष्मी लक्ष्मी सरस्वती राजपुरुष नारायण पुरुष नारायण पुरुष। ओम ओम भूर्भुवस्वः भूर्भुवस्वः महालक्ष्मी महालक्ष्मी या गच्छ इह तिष्ठ। एतानि पदार्थानि अस्मानि प्रचवन्ति महालक्ष्मी नमः। एतानि पदार्थानि अस्मानि प्रचवन्ति महालक्ष्मी नमः। एतानि पदार्थानि अस्मानि प्रचवन्ति महालक्ष्मी नमः। इदं सिन्दूरावर्णं श्री महालक्ष्मी नमः। इदं सिन्दूरावर्णं श्री महालक्ष्मी नमः। इदं सिन्दूरावर्णं श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण लक्ष्मी नारायण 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 श्रीमन्नारायण नारायण नारायण सरयुग तीर अयोध्या नगरी सरयुग तीर अयोध्या नगरी राम लखन अवतारायण हरि राम लखन अवतारायण हरि नारायण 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 प्रभु नारायण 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 बड़ी के बड़े सुदामा के तांडुल सबरी के बड़े सुदामा के तन डुल रुचि रुचि भोग लगावायन प्रभु रुचि रुचि भोग लगावायन श्रीमन्नारायण नारायण नारायण लक्ष्मी नारायण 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 सुयोधन गृह में त्यागे दुर्योधन गृह में त्यागे साग विदुर घर खावायन प्रभु साग विदुर घर खावायन हरि नारायण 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 प्रभु नारायण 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 विग्रह लड़त जल भीतर गज और ग्राह लड़े जल भीतर लड़त लड़त गज हारायन प्रभु लड़त लड़त गज हारायन प्रभु नारायण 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 लक्ष्मी नारायण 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 इदं तुलसीपत्रं श्री आदिपुरुषाय है तो बड़ी डाल दी नहीं होती। श्री आदिपुरुषाय नमः। श्री आदिपुरुषाय नमः। हमने मोबाइल में से कहीं श्री आदिपुरुषाय नमः। एक एतानि कौन? पुष्पांजलि ओम श्री आदिपुरुषाय नमः। कभी श्याम बन के चले आना प्रभु जी चले आना, कभी राम बन के कभी श्याम बन के। चले आना प्रभु जी चले आना। तुम विष्णु रूप में आना, तुम गिरपति रूप में आना। सिद्धि साथ लेके, सिद्धि साथ लेके चले आना प्रभु जी चले आना। कभी राम बन के, कभी श्याम बन के चले आना प्रभु जी चले आना। तुम राम रूप में आना, तुम राम रूप में आना। सीता साथ लेके, धनुष हाथ लेके चले आना प्रभु जी चले आना। सीता साथ लेके, धनुष हाथ लेके चले आना प्रभु जी चले आना। कभी राम बन के, कभी श्याम बन के चले आना प्रभु जी चले। तुम कृष्ण रूप में आना, तुम कृष्ण रूप में आना। साथ लेके, मुरली हाथ लेके चले आना प्रभु जी चले आना। कभी राम बन के, कभी श्याम बन के चले आना प्रभु जी चले आना। आना तुम शिव जी रूप में आना। गौड़ा साथ लेके, डमरू हाथ लेके चले आना प्रभु जी चले आना। कभी राम बन के, कभी श्याम बन के चले आना प्रभु जी चले आना। तुम विष्णु रूप में आना, तुम विष्णु रूप में आना। लक्ष्मी हाथ लेके, चक्र हाथ लेके चले आना प्रभु जी चले आना। कभी राम बन के, कभी श्याम बन के चले आना प्रभु जी चले आना। विनायकादि सूर्यादि नवग्रहेभ्यो नमः। सूर्यादि नमः। एतानि पुष्पाणि ओम साधुदेव साधुदेव सप्रीत्यदेव विनायकादि पंचक्षरी एतानि पुष्पाणि साधुदेव सप्रीत्यदेव विनायकादि पंचक्षरी एतानि पुष्पाणि ओम साधुदेव स्वप्रत्यदेव विनायकादि पंचक्षरी सूर्यादि नवग्रहेभ्यो नमः। इदं बिल्वपत्रम् ओम साधुदेव सप्रीत्यदेव विनायकादि पंचक्षरी सूर्यादि नवग्रहेभ्यो नमः। इदमन् एतानि दुर्वादलानि एतानि दुर्वादलानि साधिदैव सप्रीत्यदैव विनायकादि पंचक सहित सूर्यादि नवग्रहेभ्यो नमः। इदं दुर्वादलम् ओम साधिदैव सप्रीत्यदैव विनायकादि पंचक सहित सूर्यादि नवग्रहेभ्यो नमः। इदं दुर्वादलम्। दुर्वादलानि। एतानि दुर्वादलानि ओम साधिदैव सप्रीत्यदैव विनायकादि पंचक सहित सूर्यादि नवग्रहेभ्यो नमः। भगवान भगवान का भजन भजन। સાંભળી સુરત આવી જાય। पुष्पांजलि। दिल दीवाना हो गया। लेडीज को दो। आइए। एक पुष्पांजलि ओम साधिदैव सप्रीत्यदैव विनायकादि पंचक सहित सूर्यादि नवग्रहेभ्यो नमः। एते जप्तिला ओम सतीश राम सीताराम लक्ष्मण राम लक्ष्मणौ। सांवरी सूरत पे मोहन दिल दीवाना हो गया। सांवरी सूरत पे मोहन दिल दीवाना हो गया, दिल दीवाना हो गया, दिल दीवाना हो गया। सांवरी सूरत पे मोहन दिल दीवाना हो गया। एक ते तेरे नैन तिरछे, दूसरा काजल लगा। एक तो तेरे नैन तिरछे, दूसरा काजल लगा, तीसरा नजरे मिलाना दिल दीवाना हो गया, तीसरा नजरे मिलाना दिल दीवाना हो गया। सांवरी सूरत पे मोहन दिल दीवाना हो गया। एक दूध होठ पतले, दूसरा लाली लगाई। एक तो तेरे होठ पतले, दूसरा लाली लगा, तीसरा तेरा मुस्कुराना दिल दीवाना हो गया, तीसरा तेरा मुस्कुराना दिल दीवाना हो गया। सांवरी सूरत पे मोहन दिल दीवाना हो गया। एक तो तेरे कोमल, दूसरा मेहंदी लगी। एक तो तेरे हाथ कोमल, दूसरा मेहंदी लगी, तीसरा मुरली बजाना दिल दीवाना हो गया, तीसरा मुरली बजाना दिल दीवाना हो गया। सांवरी सूरत पे मोहन दिल दीवाना हो गया, सांवरी सूरत पे मोहन दिल दीवाना हो गया। दूसरा पायल नहीं, एक तो तेरे पाँव दूसरा पायल पड़ी, तीसरा तुम। दीवाना दिल दीवाना हो गया। तीसरी सूरत पे मोहन दिल दीवाना हो गया। एक तो तेरे कपन दूसरा एक छप्पन दूसरा खन तीसरा महीने दिल दीवाना हो गया। तीसरा खिचड़ी का खाना दिल दीवाना हो गया। सांवरे सूरत पे मोहन दिल दीवाना हो गया। सांवरी सूरत पे मोहन दिल दीवाना हो। एक तो तेरे दूसरा रुक्मिणी बड़ी, एक तो तेरे साथ राधा दूसरा रुक्मिणी खड़ी, तीसरा मीरा कबोना दिल दीवाना हो गया। तीसरा मीरा का आना दिल दीवाना हो गया। शावरी सूरत पे मोहन दिल दीवाना हो गया। एक तो तेरे देवता हो दूसरा प्रियतम मेरे, एक तो तुम देवता हो दूसरा प्रियतम मेरे, तीसरा सपनों में आना दिल दीवाना हो गया। तीसरा सपनों में आना दिल दीवाना हो गया। सावरी सूरत पे मोहन दिल दीवाना हो गया। सावरी सूरत पे मोहन दिल दीवाना हो गया।